ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डं चतुस्त्रिंशः सर्गः। सीताहरणोपदेशः। ततः शूर्पणखां क्रुद्धां ब्रुवन्तीं परुषं वचः अमात्यमध्ये संक्रुद्धः परिपप्रच्छ रावणः। कश्च रामः कथं वीर्यः किं रूपः किं पराक्रमः किमर्थं दण्डकारण्यं प्रविष्टः स दुरासदम् आयुधं किं च रामस्य निहता येन राक्षसाः करच्च निहतः संख्ये दूषणस्त्रिशिरास्तथा। इत्युक्ता राक्षसेन्द्रेण राक्षसी क्रोधमूर्छिता ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे। दीर्घबाहुर्विशालाक्षः क्षीरकृष्णाजिनाम्बरः कन्दर्पसमरूपश्च रामो दशरथात्मजः। शक्रचापनिभं चापं विकृष्य कनकाङ्गदं दीप्तान् क्षिपतिना राजान् सर्पानिव महाविशान्। नाददानं शरान् घोरान् न मुञ्चन्तं शिलीमुखान् नकार्मुकं विकर्षन्तं रामं पश्यामि संयुगे। हन्यमानं तु तत्सैन्यं पश्यामि शरवृष्टिभिः इन्द्रेणेवोत्तमं सस्यम् आहतं त्वष्मवृष्टिभिः। राक्षसां भीमरूपाणां सहस्राणि चतुर्दश निहतानि शरैस्तीक्ष्णैः तेनैकेन पदानिनाम् अर्थाधिकमुहूर्तेन करच्च सह दूषणः। ऋषीणामभयं दत्तं कृतक्षेमाच्च दण्डकाः एका कथञ्चिन्मुक्ताहं परिभूय महात्मना स्त्रीवधं शङ्कमानेन रामेण विदितात्मना। भ्राता चास्य महातेजाः गुणतस्तुल्यविक्रमः अनुरक्तश्च भक्तश्च लक्ष्मणो नाम वीर्यवान्। अमर्षि दुर्जयो जेता विक्रान्तो बुद्धिमान् बलि रामस्य दक्षिणो बाहुः नित्यं प्राणो बहिश्चरः। रामस्य तु विशालाक्षी पूर्णेन्दु सदृशानना धर्मपत्नी प्रिया भर्तुः नित्यं प्रियहिते रताम्। सासुकेशी सुनासोरुगु सुरूपा च यशस्विनी देवदेव वनस्यास्य राजदे श्रीरिवापरां। तप्तकाञ्चन वर्णाभा रक्ततुङ्गनकी शुभा सीता नाम वरारोहा वैदेही तनुमध्यमा। नैव देवी न गन्धर्वी न यक्षी न च किन्नरी नैवं रूपा मया नारी दृष्टपूर्वा महीतले। यस्य सीता भवेद्भार्यां यं च हृष्टा परिष्वजेत् अधिजीवेक्ष सर्वेषु लोकेष्वपि पुरन्दरात्। सा सुशीला वपुश्लाघ्यां रूपेणा प्रतिमा भुवि तवानुरूपा भार्या स्यात् त्वं च तस्यास्तथा पतिः। तां तु विस्तीर्ण जगणां पीनश्रोणिपयोदरां भार्यार्थे च तवानेतुम् उद्यताहं वराननां। विरूपितास्मि क्रूरेण लक्ष्मणेन महाभुज तां तु दृष्ट्वाद्य वैदेहीं पूर्णचन्द्रनिभाननां। मन्मथस्य शराणां वै त्वं विधेयो भविष्यसि यदि तस्यामभिप्रायः भार्यार्थे तव जायते। शीघ्रमुद्रियतां पातः जयार्थमिह दक्षिणः कुरु प्रियं तथा तेषां रक्षसां राक्षसेश्वर। वदात्तस्य नृशंसस्य रामस्याश्रमवासिनः तं शरैर्निशितैर्हत्वा लक्ष्मणं च महारथम्। हतनातां सुखं सीतां यथावदुपभोक्ष्यसि रोचते यदि ते वाक्यं ममैदत् राक्षसेश्वर। क्रियतां निर्विशङ्केन वचनं मम रावण विज्ञायेहात्मशक्तिं च क्रियताम बलाबलान्
सीता सर्वानवद्याङ्गी भार्यार्थे राक्षसेश्वर निशम्य रामेण शरैरजिग्मकैः कदाञ्जनस्तान् निशाचरान् करं च बुद्ध्वा निगतं च दूषणं त्वमत्र कृत्यं प्रतिपत्तुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीताहरणोपदेशो नाम 34 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।